उच्चारणं कुर्मः। मिलित्वा एव कुर्वन्तु। स्वेच्छाकेसरिणः अनेन मङ्गलपद्येन आनन्दवर्धनः ध्वन्यालोकग्रन्थस्य आरम्भं करोति। अस्मिन् विषये व्याख्यानं सञ्जातमस्ति, अतः ततः अग्रे चलामः। प्रथमा कारिकाया वर्तते। तस्यां कारिकायां उक्तमस्ति प्रतिज्ञावाक्यं काव्यस्यात्मा ध्वनिरिति बुधैः यः समाम्नात् पूर्वस्तस्याभावो जगदुरपरे वाक्तमाहुस्तमन्ये केचिद्वाचां स्थितं विषये तत्त्वमुचुस्तदीयं तेन पूर्वः सरलयमनैः प्रीयते तत्स्वरूपम्। अत्र अस्माकं अस्यां कारिकायां यदुक्तमस्ति तस्मिन् विषये प्रायः सर्वमपि भवन्तः ज्ञातवन्तः। अत्र त्रयाणां मतानाम् उल्लेखः वर्तते। तदुत्तरं किमर्थम् आनन्दवर्धनः ध्वनितत्त्वस्य प्रतिपादनं करोति, तस्य लक्षणं प्रस्तौति इति तेन अत्र प्रतिज्ञा कृता। अग्रे कथ्यते बुधैः काव्यतत्त्वविद्भिः काव्यस्यात्मा ध्वनिरिति संहितः। अत्र बुधैः वैयाकरणैः प्रागेव काव्यतत्त्वस्य वर्णनं कृतं वर्तते। प्रथमम् एव सः कथयति यत् काव्यस्यात्मा ध्वनिः इति अस्माकं प्रतिज्ञा वर्तते, किन्तु ध्वनितत्त्वम् अपूर्वमस्ति इति नास्ति। प्रागपि वैयाकरणाः अस्मिन् विषये प्रतिपादितवन्तः। अतः वयं किं वक्तुं शक्नुमः, ध्वनिकारस्य ध्वनिसिद्धान्तस्य आधारः वैयाकरणानां स्फोटवादः वर्तते। तर्हि सः तदेव सूचयति, परम्परया यः समाम्नात् पूर्वः, समाम्नातः इत्युक्तौ आसमन्तात् नातः प्रकटितः, एवं नास्ति केवलं सङ्केतमात्रं कृतं स्यात्, सम्यक्तया प्रतिपादितमस्ति शास्त्रान्तरे इति सः अत्र कथयति। तस्य सर्वोदयजनमनः प्रकाशमानस्याप्यभावमन्ये जगदुः यत् तादृशं तत्त्वं यस्य सम्यक्तया प्रकाशनं प्राग्जातमस्ति तस्यापि केचन जनाः अभावं सूचयन्ति। किं स अभाववादिनां मतमत्र दर्शयति, जिस मत का बहुत सुष्ठु रूप से सम्यक प्रकार से भली भांति विवेचन किया जा चुका है अन्य शास्त्रों में, व्याकरणादि शास्त्रों में, उस तत्व का भी जो अभाववादी लोग हैं वो क्या कहते हैं कि ध्वनि तत्व नाम का कोई तत्व है ही नहीं, ध्वनि जैसा कोई तत्व है ही नहीं, उसका साक्षात भाव। अग्रे आगच्छतु माधुरी, इतोपि अग्रे एव आगच्छतु, तत्र आसन्नं मध्ये तत्र स्वीकरोतु। फिर क्या कहा, तदभाववादिनां चामि विकल्पाः सम्भवन्ति, तेषाम् अभाववादिनाम् एते विकल्पाः सम्भवन्ति। तर्हि त्रयाणां विकल्पानां विषये भवन्तः पठितवन्तः। तत्र केचन जनाः वदन्ति ध्वनिः नास्ति, केचन वदन्ति स्यात्, पूर्वं बहूनि तथा काव्यस्य उत्कर्षाधायकतत्त्वानि उक्तानि सन्ति अलङ्कारादयः, तत्रैव ध्वनिनामकः कश्चित् किञ्चित् अपूर्वतत्त्वं किञ्चित् तत्त्वं स्यात् इति केचन वदन्ति। केचन वदन्ति किमपि यदि अस्ति चेदपि एतानि यानि तत्त्वानि उक्तानि, अलङ्कारः, रीतिः इत्यादीनि यानि तत्त्वानि उक्तानि, तेभ्यः अतिरिक्तं किमपि तादृशं तत्त्वं न पश्यामः, अतः तस्य वर्णनं निरर्थकमेव, पृथक्तः तत्र तस्य प्रदर्शनं मास्तु इति ते वदन्ति। एवं त्रयः विकल्पाः सम्भवन्ति। तर्हि एकवारं पङ्क्तिं पठामि, तर्हि भवतां किम् एवं खण्डितं न भवेत् इति कृत्वा आरम्भतः एव वयं पठन्तः स्मः। तत्र केचिदाचक्षीरन् शब्दार्थशरीरं तावत् काव्यं, तत्र च शब्दगताश्चारुत्वहेतवो अनुप्रासादयः प्रसिद्धा एव। शब्दालङ्काराणां विषये अत्र सङ्केतः कृतः। किं काव्यस्य शरीरं किं भवति, शब्दार्थमयं भवति। तत्र मम्मटः अपि तथैव कथयति, केऽपि तस्मिन् विषये विवादं न कुर्वन्ति, यतोहि शब्दार्थयोः साहित्यमेव काव्यं भवति, तत्र विशेषणानि भिन्नानि भिन्नानि भवन्ति। तर्हि किम् उक्तं, शब्दगताश्चारुत्वहेतवः प्रसिद्धाः के, अनुप्रासादयः। अनुप्रासादयः ये अलङ्काराः सन्ति
शब्दे चारुत्वं जनयन्ति, ते प्रसिद्धाः एव। पुनश्च अर्थगताश्चोपमादयः वर्णसङ्घटनाधर्माश्च ये माधुर्यादयस्तेऽपि प्रतीयन्ते। अत्र वामनादयः ये आचार्याः सन्ति, ये रीतिवादिनः सन्ति, ते गुणानां विषये कथयन्ति, इत्युक्ते रीतिरेव आत्मा इति ते कथयन्ति। तेषामपि अत्र सङ्ग्रहः कृतः। इतोपि अर्थालङ्कारविषयेपि तेन उक्तं यत् उपमादीनामपि वर्णनं जातमेव, पुनश्च गुणानामपि वर्णनं कृतमस्ति। तर्हि एते चारुत्वहेतवः अस्माकं पुरतः वर्तन्ते एव। पूर्वमेव विद्वद्भिः एतानि तत्त्वानि विवेचितानि वर्तन्ते। तद् अनतिरिक्तवृत्तयोऽपि याः कैश्चित् उपनागरिकाद्याः प्रकाशिताः ताः अपि गताः श्रवणगोचरम्। ये वृत्तयः भवन्ति, पाञ्चाली, वैदर्भी, उपनागरिका इत्यादयः याः वृत्तयः भवन्ति ताः अपि चारुत्वहेतवः भवन्ति। तासां विषये अपि अस्माभिः श्रुतम्। एक एक करके सभी मतों के बारे में यहाँ पे आनंदवर्धन उल्लेख कर दे रहे हैं कि आप कहते हैं कि आपका ये जो ध्वनि है यही काव्य के चारुत्व का हेतु है, या काव्य में जो अपूर्व चमत्कार उत्पन्न होता है उसका कारण ये ध्वनि ही है। तो आप ये बताइए कि पहले इतने जो काव्य के उत्कर्ष हेतु, काव्य में चारुत्व के जो हेतु है उनका वर्णन किया गया है। शब्दालंकार हो, अर्थालंकार हो, तो अनुप्रास का एक उदाहरण दिया, उपलक्षण है, उससे सारे शब्दालंकारों का ग्रहण करना है। उपमा भी उपलक्षण है, तो उपमा आदि अर्थालंकारों का भी वर्णन किया है। उनके अलंकारों के माध्यम से काव्य में चमत्कार का दर्शन हम करते हैं, ऐसा विद्वानों ने पहले ही वर्णन कर दिया है। और कुछ जो विद्वान हैं वो रीति तत्वों को मानते हैं, तो उन्होंने रीति का, गुणों का, इनका भी वर्णन किया है कि इनके माध्यम से हम काव्य को उत्कृष्ट बनाते हैं, या ऐसा जो काव्य होता है वो उत्तम काव्य की श्रेणी में आता है ना। उससे काव्य में सौंदर्य का आधान होता है। इसीलिए जो कवि के वाक्य हैं वो हमारे वाक्यों से भिन्न होते हैं, क्योंकि वहाँ पे कोई अतिशय सौंदर्य का बोध हो रहा है जो कि सामान्य हम अयं गच्छति, अयम् आगच्छति, एतेषु वाक्येषु तादृशं तु किमपि न भवति। तो आनंदवर्धन ये कह रहे हैं कि जब ये सब बताया जा चुका है, हमने ये सब पहले ही सुना है। ये किनका मत बता रहे हैं? जो अभाववादी, जो नहीं मानते हैं कि ध्वनि नामक कोई तत्व है। फिर आगे कहा, रीतयश्च वैदर्भी प्रभृतयः तच्चतिरिक्तः कोऽयं ध्वनिर्नामेति इति प्रथमं यत् आक्षेपं कुर्वन्ति एते अभाववादिनः, तेषामत्र संग्रहः कृतः एतासु पङ्क्तिषु। अग्रे उच्यते, अन्ये ब्रूयुः नास्त्येव ध्वनिः। एते भिन्नप्रकारकं वदन्ति, सर्वेपि वस्तुतः अभावमेव सूचयन्ति, किन्तु अत्र त्रयः प्रकाराः सन्ति, अतः एवं त्रयः विकल्पाः इति तेन सूचिताः। अन्ये ब्रूयुः नास्त्येव ध्वनिः। प्रसिद्धप्रस्थानव्यतिरेकिणः काव्यप्रकारस्य काव्यत्वहानेः सहृदयहृदयाह्लादिशब्दार्थमयत्वमेव काव्यलक्षणं। न चोक्तप्रस्थानातिरेकिणो मार्गस्य तत्सम्भवति, न च तत्समन्तानन्तः पातिनः। सहृदयान् कांश्चित् परिकल्प्य तत्प्रसिद्धया ध्वनौ काव्यव्यपदेशः प्रवर्तितोऽपि सकलविद्वन्मनोग्राहिताम् अवलम्ब्यते। किं ते कथयन्ति यत् ये प्रसिद्धप्रस्थानानि वर्तन्ते तत्रैव अन्तःपातः भवतु अस्य ध्वनेः। यदि पृथक्तः किमपि भवन्तः वर्णयन्ति चेदपि तादृशं ये सहृदयाः सन्ति तेषां कृते किमपि आनन्दजनकं तादृशं तत्त्वं स्यात् इति वयं वक्तुं न अर्हामः। किं तत्रैव अन्तःपातः भवतु, ये चारुत्वहेतवः उक्ताः तत्रैव ध्वनितत्त्वस्यापि अन्तर्भावः भवतु इति एते कथयन्ति। भवति चेदपि तत् तादृशं किमपि सुन्दरं तत्त्वं न भविष्यति इति ते पूर्वमेव अत्र ऊहां कुर्वन्ति। पुनरपरे तस्याभावम् अन्यथा कथयेयुः। ये अन्ये सन्ति तृतीयाः, न सम्भवत्येव ध्वनिर्नाम अपूर्वः कश्चित्। एते तु एकतन्त्रेणैव कथयन्ति तादृशः अपूर्वः तत्त्वः ध्वनिनामकः कश्चन नास्ति एव इति।
कमनति वर्तमानस्य तस्योक्त्वेष्वेव चारुत्वहेतुष्वन्तर्भावात् हेतुं तत्र प्रदर्शयन्ति। यानि कमनीयतत्त्वानि प्राग् उक्तानि तेषु एव अस्य तत्त्वस्यापि अन्तर्भावात् अपूर्वः कश्चित् ध्वनिः अस्ति इति वक्तुं न शक्नुमः। तर्हि हेतुमपि ते प्रदर्शयन्ति। तेषाम् अन्यतमस्यैव वा अपूर्वसमाख्यामात्रकरणे यत् किञ्चन कथनं स्यात्। यदि भवन्तः केवलमेवं ध्वनितत्त्वस्य किमपि परिभाषां कृत्वा तस्य वर्णनं कुर्वन्ति तर्हि तादृशं वर्णनं तुच्छरूपमेव स्यात्। इत्युक्तौ यत् नास्ति तस्य प्राक् भवन्तः परिभाषां कुर्वन्ति, तदुत्तरं तत्तत्त्वं कीदृशं पूर्वं केनापि न ज्ञातं न उक्तम्। इत्युक्ते एते ये अभाववादिनः सन्ति तैः न ज्ञातं। वैयाकरणाः अन्ये च विद्वांसः ते जानन्ति इति तु आनन्दवर्धनः प्रागेव कथयति। किन्तु किम् एते अभाववादिनः किं कथयन्ति, भवन्तः एकं तु तादृशं किमपि तत्त्वम् अत्र विवेचयन्ति यद् नास्ति एव पृथक्तः, पुनश्च तस्य सर्वोत्कृष्टतामपि प्रतिपादयन्ति इति तु कथमस्ति, अन्याय्यमस्ति एतेषां मतं। तर्हि एतत् न उचितम् इति एतेषां मतं। किञ्च वाग्विकल्पानाम् आनन्त्यात् सम्भवत्यपि वा कस्मिंश्चित् काव्यलक्षणविधायिभिः प्रसिद्धैरप्रदर्शिते प्रकारलेशे ध्वनिरिति यदेतत् भावानामुकुलितलोचनैर्नृत्यते तत्र हेतुं न विद्मः। एवं उपहासपूर्वकं कथयति यत् किमपि ईदृशं नास्ति। एवं वयं वाग्विलासेन यत् किमपि वक्तुम् अर्हामः, तर्हि अत्र किं वदति सः, यस्य लेशमात्रमपि उपस्थितिः न दृश्यते तत्र भवन्तः वदन्ति ध्वनिः ध्वनिः, एवं नेत्रं निमील्य नृत्यं कुर्वन्ति यथा भवति। क्वचित् वृष्टिः न भवति चेदपि कश्चन एवं नृत्यं कुर्यात्, महती वृष्टिः अस्ति सुन्दरं परिवेशं पश्यामि एवं वदति, मेघगर्जनं भवति, किमपि नास्ति, किन्तु सः नेत्रं निमील्य यथा नृत्यं करोति। किमर्थं, तस्य हृदये यत् किमपि अस्ति सः एवं बहिः अपि पश्यति। तर्हि तेषामेव उपहासपुरस्सरम् अत्र उच्यते। किं यत् यादृशं तत्त्वं नास्ति तस्यापि भवन्तः ध्वनिः एवं कृत्वा एवं नृत्यं कुर्वन्तः सन्ति। एवं यथा उपहासेन वयं वदामः तादृशमेव अत्र सः वदति। तत्र हेतुं न विद्मः, तस्मिन् वयं कारणमपि न पश्यामः। यथा कश्चन उन्मत्तः अस्ति तर्हि सः एवं करोति चेत् चलति, तत्र कारणत्वं किम् अस्ति, तस्य उन्मत्तता। सः न जानाति किमपि, अतः सः वृष्टिः न भवति चेदपि वृष्टिः इति कथयति, किमपि तथा नास्ति चेदपि। किन्तु अत्र किं कारणं, भवन्तः ध्वनिः नास्ति चेदपि ध्वनिः इति कथयन्ति, तत्र वयं हेतुं न विद्मः इति। सहस्रशोऽपि महात्मभिः अन्यैः अलङ्कारप्रकाराः प्रकाशिताः प्रकाश्यन्ते च। किं कथयन्ति एते, सहस्रशः विद्वांसः प्राक् अलङ्काराणां विषये उक्तवन्तः, इतोपि कथयन्ति। मतलब नित नए ऐसे विद्वान हो रहे हैं जो कि नए नए अलंकारों को आपके सम्मुख प्रस्तुत कर रहे हैं। तो उन अलंकारों में ही पहले ही कह चुके हैं कि उन अलंकारों में ही कहीं आप इस ध्वनि का अंतर्भाव कर लो। तो क्या कह रहे हैं कि हजारों लोग अलंकारों का वर्णन पहले कर चुके और कर भी रहे हैं, और आप हो कि ध्वनि करके नृत्य कर रहे हो। पुनः किमुक्तं, न च तेषाम् एषा दशा श्रूयते, तेषां तु ईदृशी स्थितिः नास्ति। ते तु अलङ्काराणां विषये कथयन्ति, अलङ्कारस्य मार्गः सुप्रतिष्ठितः, ते इतोपि नूतनानाम् अलङ्काराणां प्रदर्शनं कुर्वन्ति, तेषाम् ईदृशी दशा न दृश्यते। किन्तु भवन्तः तु यत् नास्ति तस्मिन् विषये निरर्थकं तस्य स्थापनं कृत्वा अत्र नृत्यन्तः सन्ति। अतः किमुच्यते, तस्मात् प्रवादमात्रं ध्वनिः, केवलं निरर्थकः वाग्विलासः यथा भवति, किमपि नास्ति चेदपि वयं वदामः। तर्हि यथा उन्मत्ताः जनाः भवन्ति, ते किं वदन्ति, पश्यन्तु इतः सिंहः आगच्छति, अरे अत्र मम पुरतः आगत्य गजः तिष्ठति, यत्किमपि यथा वदन्ति। यथा यद् नास्ति तदपि, यत्र वयं पुष्पं न पश्यामः वदन्ति आकाशे पुष्पं पश्यन्तु, ईदृशं यत्किमपि वक्तुम् अर्हन्ति। तर्हि
तादृशमेव एते अपि वदन्ति इति अभाववादिनः कथयन्ति। तर्हि ते स्वस्य मतं सम्यक्तया स्थापितवन्तः। तथा चान्येन कृत एवात्र श्लोकः। एकः श्लोकः अपि अत्र सूचितः। सूचितं वा अस्मिन् विषये परागमहोदयेन यदा पाठितं? तर्हि क्रमेण वयं पठामः एवं यथा चलन्तः स्मः। हाँ, यस्मिन्नस्ति न वस्तु किञ्चन मनः प्रह्लादिसालंकृति व्युत्पन्नैरचितं च नैव वचनैर्वक्रोक्तिशून्यं च यत् काव्यं तद्ध्वनिना समन्वितमिति प्रीत्या प्रशंसन् जडो नो विद्मो अभिधादिति पृष्ठः स्वरूपं ध्वनेः। एतावत् अभाववादिनां सर्वं मतं संस्थाप्य अस्मिन् पद्ये इतोपि उपसंहारं करोति। किं वदति? यत्र मनसि आह्लादः भवति केन अलङ्कारेण, तादृशम् अलङ्कारमपि यत्र वयं न पश्यामः, इतोपि वक्रोक्तिशून्यता अपि वर्तते। वक्रोक्तिः अपि वस्तुतः अलङ्कारः एव, किन्तु यथा कुन्तकेन तु काव्यस्य आत्मतत्त्वरूपेण एव वक्रोक्तेः वर्णनं कृतं वर्तते। अतः वक्रोक्तेः अत्र भिन्नतया तेन ग्रहणं कृतं। यत्र वक्रोक्तिः अपि नास्ति, अलङ्कारशून्यता अपि वर्तते, तत्र ध्वनि इति कथयित्वा एवं यः जडमति अस्ति सः एवं प्रसन्नतां प्रदर्शयति। तत्र किं कारणम् इति वयं ज्ञातुं न अर्हामः। जो कुछ भी अभाववादियों को कहना है वो सब उन्होंने अंत में इस एक श्लोक में, पद्य में उपसंहार के रूप में कह दिया कि जो ध्वनि नाम का कोई तत्व लोक में नहीं है, ऐसे कोई काव्य आप देखते हैं, उस काव्य में कोई कह रहा है यहाँ ये अलंकार है, कोई कह रहा है यहाँ वक्रोक्ति है, और आप वहाँ पर ध्वनि ऐसा कुछ अन्वेषण कर रहे हो और अपने ही मन में प्रसन्न हो रहे हो, तो ऐसा जो जड़मति है उसकी जड़ता का कारण क्या है वो हमें समझ में नहीं आता। तो ऐसा काव्य जहाँ पे कुछ अलंकार आदि नहीं दिख रहे हैं, लेकिन आप कह रहे हो ये उत्तम काव्य है क्योंकि यहाँ पे ध्वनि तत्व है, और तब जबकि वो ध्वनि तत्व है ही नहीं, तो उसमें कारण क्या है? तो ऐसा जो व्यक्ति कहता है वो कैसी मति वाला होगा? वो जड़मति वाला ही होगा। तो पूर्णतः उपहास करते हुए जो भी उन्हें कहना था वो सब कह दिया, और उनके इस मत को ध्वन्यालोककार ने अपने ग्रंथ में सबसे पहले उपस्थापित किया। अनन्तरं द्वितीयम् अस्मिन् विषये तु वयं पठितवन्तः परह्यः भाक्तमाहुस्तमन्ये। एते अभाववादिनः, केचन सन्ति भाक्तवादिनः। अन्ये तं ध्वनिसंहितं काव्यात्मानं गुणवृत्तिरित्याहुः। तर्हि एतत् अस्माभिः पठितमस्ति, अतः केवलं मूलपाठं कृत्वा अग्रे चलामः। केचन भाक्तवादिनः वदन्ति गुणवृत्तिः एव ध्वनिः वर्तते। तत्र अस्माभिः ज्ञातमासीत् यत् तत्र पर्यायः अपि नास्ति, लक्षणमपि नास्ति, उपलक्षणमपि नास्ति, त्रयाणां खण्डनमपि अस्माभिः ज्ञातं। यद्यपि च ध्वनिशब्दसङ्कीर्तनेन काव्यलक्षणविधायिभिः गुणवृत्तिरन्यो वा कश्चित् प्रकारः प्रकाशितः, तथापि अमुख्यवृत्त्या काव्येषु व्यवहारं दर्शयता ध्वनिमार्गो मनाक् स्पृष्टोऽपि न लक्षित इति परिकल्प्येव उक्तं भाक्तमाहुस्तमन्ये। अत्र मया तद्दिने सूचितमासीत्, केवलं पुनः एकया पंक्त्या वदामि। ये क्या कह रहे हैं कि ये जो भाक्तवादी हैं, इन लोगों ने ध्वनि तत्व है ऐसे मार्ग का थोड़ा सा स्पर्श तो किया, क्योंकि इन्होंने ये तो माना कि मुख्य वृत्ति के अलावा भी एक अमुख्य वृत्ति होती है। सारे ही अर्थ अभिधेय नहीं है। अभिधा शब्द शक्ति से ही हमें पूरा ज्ञान होना संभव नहीं है, और नहीं काव्य में जो वर्णन होता है वहाँ पूरा वर्णन अभिधा शब्द शक्ति के द्वारा करना संभव है, और नहीं वो चमत्कार पूर्ण अर्थ अभिधा शब्द शक्ति के द्वारा ज्ञात होना संभव है। इसीलिए इन्होंने थोड़ा सा स्पर्श तो किया, क्योंकि ये मुख्यार्थ बाद तक तो गए और फिर आगे इन्होंने लक्षणा की बात कही, लेकिन उसके बाद भी इन्होंने व्यंजना का तो लक्षण नहीं किया, मतलब ध्वनि का लक्षण तो नहीं किया। मनाक् स्पृष्टो भी न लक्षिता। थोड़ा सा ये अपने मार्ग से आगे तो चले, हमारे मार्ग में आने वाले थे, लेकिन वहीं रुक गए। क्या कह दिया कि नहीं, लक्षणा में ही इसका अंतर्भाव कर लेंगे।
केचित् पुनर्लक्षणकरणशालीनबुद्धयोः ध्वनेस्तत्त्वं गिरामगोचरं सहृदयसंवेद्यमेव समाख्यातवन्तः। तेनैवं विधासु विमतिषु स्थितासु सहृदयमनः प्रीतये तत्स्वरूपं ब्रूमः। अत्र अस्मिन् प्रकरणे ते शालीनबुद्धयः ये सन्ति अनिर्वचनीयतावादिनः तेषां विषये उक्तवन्तः। ते कथं सन्ति? ध्वनेस्तत्त्वं वक्तुं न शक्नुमः इति ध्वनिनामकं तत्त्वं वयं जानीमः, किन्तु कीदृशं तत्? गिरामगोचरं, केवलं सहृदयजनैः एव ज्ञायते, अस्माभिस्तु न ज्ञायते, ज्ञायते चेदपि वर्णितुं न शक्यते इति। तो ये जो शालीन बुद्धि वाले लोग हैं, अप्रगल्भ मति वाले जो लोग हैं, है ना, जिनकी मति प्रौढ़ नहीं है, जिनकी मति में प्रगल्भता प्रौढ़ता नहीं है, वे इस तत्व को नहीं जान सकते। हमने सहृदय शब्द का अर्थ भी उस दिन देखा था, ठीक है ना। क्या उसकी परिभाषा किसको याद है? हाँ बता तू। सहृदयाः ततः प्रागपि आसीत्। एतत् कथम् उत्पद्यते तर्हि वारं वारं ते काव्यानाम् अभ्यासं कृतवन्तः, अतः अभ्यासवशात् तेषां मतिः तादृशी जाता। तर्हि ते तत्र प्रतीयमानार्थमपि अवगन्तुं शक्नुवन्ति इति। तर्हि एतेषां मतमपि एते उपस्थापितवन्तः। तेनेवं विधासु विमतिषु स्थितासु, एवं जनानाम् अत्र मतभेदं वयं दृष्टवन्तः। इसीलिए हम सर्वदयों के मन में प्रसन्नता उत्पन्न हो, अतः इस ध्वनि तत्व का हम क्या करते हैं? लक्षण करते हैं। आपको हम बताते हैं कि ध्वनि तत्व क्या होता है। एवं क्रमेण पठन्तः स्मः, अतः पुनः अस्य एकवारं भवन्तः गत्वा पङ्क्तिशः शब्दशः स्वयमपि अध्ययनं कुर्वन्तु, तेन इदानीं स्थिरं भवति, नो चेत् पुनः विस्मरणं भवति सर्वम्। अस्माभिः सर्वमपि एकमेकं शब्दमपि अत्र दृष्ट्वा एव पठ्यते, तस्य अर्थोऽपि ज्ञायते। तत्र यदि किञ्चित् विशिष्टं कथनीयमस्ति तदपि अहं कथयन्ती अस्मि, अतः भवन्तः एतत् सर्वम् इदानीं सम्यक्तया पठित्वा स्थापयन्ति, पुनः द्वित्रिवारमस्य अभ्यासं कुर्वन्ति चेत् दृढं भवति, अनन्तरं विस्मरणं न भविष्यति। तर्हि अग्रे किं? तस्य हि ध्वनेः स्वरूपं सकलसत्कविकाव्योपनिषद्भूतमतिरमणीयमणीयसीभिरपि चिरन्तनकाव्यलक्षणविधायिनां बुद्धिभिरनुन्मीलितपूर्वम् अथ च रामायणमहाभारतप्रभृतीनि लक्ष्ये सर्वत्र प्रसिद्धव्यवहारं लक्षयतां सहृदयानामानन्दो मनसि लभतां प्रतिष्ठामिति प्रकाश्यते। किमर्थं प्रकाशनीयं? तस्य अत्र प्रयोजनमपि सूचयन्ति। यत् तत्त्वमस्ति ध्वनिस्वरूपं तत् कुत्र दृश्यते? सत्कवीनां काव्येषु दृश्यते। पुनश्च किम् उक्तं? तत्र रामायणं महाभारतम् इति उदाहरणद्वयमपि दर्शितम्। अर्थात् वाल्मीकिव्यासयोः यत् काव्यं वर्तते तत्र अस्य ध्वनितत्त्वस्य वयं दर्शनं कर्तुम् अर्हामः। पुनश्च तत् ध्वनितत्त्वम् एवं सर्वत्र सर्वेषु काव्येषु दृश्यते इत्यपि नास्ति, अग्रे ते सूचयिष्यन्ति। अत्र द्वयोः काव्ययोः यत् उदाहरणं दत्तं तत् आर्षकाव्यम् ऋषिभिः कृतम्, अतः आर्षकाव्यमिति कथ्यते। तर्हि तस्य उदाहरणं दत्तं यत् तत्र तेषु काव्येषु अथवा तयोः काव्ययोः तस्य वर्णनं प्रसिद्धम्, इत्युक्ते तत्र पदे पदे ध्वनितत्त्वस्य वयं दर्शनं कुर्मः चेदपि अन्यैः तु न ज्ञायते। अत एव इदानीम् अभाववादिनः, अनिर्वचनीयतावादिनः, पुनश्च भाक्तवादिनः स्वमतम् उपस्थापितवन्तः। अतः यद्यपि तयोः काव्ययोः अस्माभिः दृष्टं चेदपि वयम् अस्य लक्षणं कुर्मः, तस्य लक्षणं प्रकाश्यते इति उक्त्वा अग्रे कथयन्ति। प्रतीयमानार्थविषये सूचयिष्यन्ति। अत्र लोचनटीकायाम् एकं सम्यक् पद्यं दत्तमस्ति। यत्र सहृदयानां वर्णनं क्रियते तत्र उक्तमस्ति, प्रतीयमानार्थः तैः एव ज्ञायते। इत्युक्ते ते अनिर्वचनीयतावादिनः उक्तवन्तः यत् सः अर्थः तु केवलं सहृदयेनैव ज्ञायते, अतः
सः अर्थः कीदृशः इतोपि ते सहृदयाः कीदृशाः तत्र लोचनकारः कथयति योऽर्थो हृदयसंवादी तस्य भावो रसोद्भवः शरीरं व्याप्यते तेन शुष्कं काष्ठमिवाग्निना। तर्हि यथा शुष्कं काष्ठं भवति तत्र वयं यदि अग्निसम्पर्कः भवति तत्र तर्हि किं भवति झटिति अग्निः सर्वत्र व्याप्तः भवति। तर्हि शुष्ककाष्ठे यथा अग्नेः व्याप्तिः भवति अग्नेः यथा प्रसारणं भवति तथैव सहृदयानां मनसि तस्य प्रतीयमानार्थस्य झटिति अवगमनम् अवबोधः जायते, है ना। जैसे कि कोई पद्य पढ़ा जा रहा है या आप कोई नाटक देख रहे हैं तो जो सामान्य बुद्धि वाला व्यक्ति है वो उसे समझने का प्रयत्न करता है क्योंकि उसकी बुद्धि में उस अर्थ का झटिति स्फुरण नहीं हो रहा है क्योंकि वो सहृदय नहीं है, या ये कहेंगे कि उसने काव्यों का अभ्यास नहीं किया है, न काव्यों को लिखा है, न पढ़ा है, न सुना है, न देखा है। तो उसका वैसा अभ्यास न होने के कारण जो अर्थ का प्रदर्शन हो रहा है या श्रवण हो रहा है उसका वो अवगमन अवबोध उस स्तर पे नहीं कर पा रहा है। लेकिन जो सहृदय है उसकी स्थिति कैसी होती है, जैसे कि शुष्क काष्ठ होता है वहाँ पे अग्नि संपर्क होते ही उसमें जल्दी से वो अग्नि फैल जाती है ना। अगर आर्द्र ईंधन संयोग है, गीली लकड़ी है तो धीरे धीरे जलेगी ना और खूब धूम भी होता है वहाँ। वस्तु तो वो उदाहरण उसी विषय में ही है जो कल हम हम हेत्वाभास का जो प्रकरण देख रहे थे वहाँ पर जो व्याप्यत्वा सिद्धि है वहाँ पे जो उपाधि है वहाँ उस प्रकरण में उसका पूर्णतः उल्लेख फिर किया गया है। तो शुष्क जो काष्ठ होता है वैसी स्थिति ही सहृदय के मन की भी होती है क्योंकि वो झटिति उन अर्थों को समझ लेता है, इसीलिए वो सहृदय है। और वो अर्थ प्रतीयमान अर्थ है जिसको सामान्य व्यक्ति नहीं समझ पा रहा है। तो एक ही सभा में दोनों प्रकार के लोग बैठे होते हैं, है ना। प्रतिभा का वर्णन करते हुए कहा है कि जो रंग मंडप है, जो अभिरंग गृह है, वहाँ पर जो सहृदय है वो ही उसके रस का भोग कर रहा है। बाकी और भी बैठे तो वहाँ लोग हैं लेकिन वो कैसे हैं, काष्ठ कुड्याश्म सन्निभाहा, जैसे कि लकड़ियाँ हैं, जैसे पत्थर है, ऐसे ही वो है। इस भवन में ये खिड़कियाँ लगी है, पंखे झूल रहे हैं, है ना, दीवारें हैं, पत्थर वगैरह सब हैं। तो जिनको ये काव्य का रस अनुभूत नहीं हो रहा उनमें और उन दीवारों पंखों में क्या अंतर है, दोनों एक जैसे ही हैं, है ना। तो जिसमें प्रतिभा होती है वो वासना होती है, सवासनानां सभ्यानां रसास्वादनम भवेत् कहा है। जिनमें वो वासना है जो प्रतिभा के नाम से भी कही जाती है, उसका भी अभी आगे उल्लेख आ रहा है। तो ये वासना, ये जो संस्कार है, ये संस्कार कैसे आता है, ये कई कई जन्मों से संचित ये होता है। कई कई जन्मों में हमने क्या क्या काव्य पढ़े हैं, सुने हैं, कौन कौन सी विद्या हमने अधिगृहित की है, उन सब से ये संस्कार बनता है। और इसीलिए आपका जो भिन्न भिन्न अर्थ का ग्रहण करना और आपकी बुद्धि में उस अर्थ की स्थिति होना, इसमें भेद में मूलतः वही संस्कार ही होता है ना। जिसका जितना संस्कार पहले से दृढ़ है उसमें झटिति ग्रहण भी होगा, धारण भी हो जाएगा और विस्मरण भी नहीं होगा। अगर आपका संस्कार शिथिल है तो ग्रहण होने के पश्चात भी उसका विस्मरण हो जाएगा, है ना। तो ये यहाँ पर फिर इन्होंने अभिनव गुप्त ने लोचन टीका में तो बहुत विस्तार से एक एक शब्द को कहा है, समझाया है। अभी हम इसको तो नहीं देख पाएंगे, नहीं तो हमारा विषय पूरा नहीं होगा, है ना। किंतु ये जो आनंदवर्धन कह रहे हैं उनकी बात को तो हम पूरा समझेंगे और जहाँ अत्यावश्यक है वहाँ पर लोचनकार के मत को भी देख लेंगे। तो अभी उसी क्रम में क्या कहते हैं, तत्र ध्वनेरेव लक्षयितुम् आरब्धस्य भूमिकां रचयितुम् इदम् उच्यते। अग्रे प्रतिज्ञा जाता यद्ध्वनेः लक्षणं ब्रूमः, तत्र उच्यते भूमिका। तस्य भूमिका कीदृशी भवेत्, तर्हि अत्र लक्षणं क्रियते। यो अर्थः सहृदयः श्लाघ्यः काव्यात्मेति व्यवस्थितः वाच्यं प्रतीयमानाख्यौ तस्य भेदावौ स्मृतौ। यो अर्थः, कः अर्थः, सः प्रतीयमानार्थः अथवा अत्र ध्वनिः इति। यतोहि अग्रे पुनः उच्यते अस्मिन् विषये विश्वनाथेन तत्र
प्रश्नः उत्थापितः यत् प्राक् वदति प्रतीयमानार्थः एव ध्वनिः एवम् अनन्तरं कथयति यो अर्थः सहृदयः श्लाघ्यः तस्य वाच्यप्रतीयमानाख्यौ द्वौ भेदौ स्मृतौ तर्हि अत्र स्वस्य वचनस्यैव व्याघातं प्रदर्शयति आनन्दवर्धन इति विश्वनाथः तत्र प्रश्नं करोत्येव। तर्हि अत्र सः हृदयः कीदृशः तर्हि अत्र सामान्यतया ज्ञातव्यः तादृशः अर्थः यः सहृदयानां हृदये चमत्कारं जनयति तादृशः यः अर्थः भवति सः द्विविधः भवति वाच्यार्थः प्रतीयमानार्थश्च सः सहृदयश्लाघ्यः भवति पुनश्च तत्र काव्यस्य आत्मतत्त्वरूपेण तस्य स्थापना कृता एतैः कृता प्रागपि विद्वद्भिः कृता इति एते अङ्गीकुर्वन्ति। अग्रे काव्यस्य हि ललितोचितसन्निवेशचारुणः शरीरस्यैव आत्मा साररूपतया स्थितः सहृदयश्लाघ्यो यो अर्थस्तस्य वाच्यः प्रतीयमानश्चेति द्वौ भेदौ। तर्हि तस्यैव व्याख्यानमत्र कृतवन्तः वृत्तिवाक्ये यत् यत्र ललितोचितसन्निवेशः भवति एवं सामान्यवार्तासु ईदृशं सन्निवेशं वयं न पश्यामः यथा वयमपि इदानीं वार्तालापं कुर्मः अत्र तु वयं काव्यव्यवहारं न कुर्मः तर्हि सः अर्थः किञ्चित् भिन्नः भवति अतः एव अत्र विशेषतया उक्तं यत्र ललितपद्यानां सन्निवेशः वर्तते यत्र चारुत्वस्य उत्कर्षं वयं पश्यामः तादृशः यः अर्थः भवति सः अर्थः शब्दार्थौ शरीरमिति उक्तं काव्यस्य तत्र आत्मतत्त्वरूपेण तस्य अर्थस्य स्थितिः भवति तस्य द्वौ भेदौ भवतः वाच्यार्थः प्रतीयमानार्थश्च। अग्रे कथ्यते अत्र विशेषः नास्ति कश्चन अतः झटिति अग्रे चलामः। किं अत्र ये सहृदयाः सन्ति ते यदा तस्य कथयन्ति यत् उत्तमम् तदेव स एव प्रतीयमानार्थः अङ्गीक्रियते इति। सामान्यजनैः यदुच्यते सुन्दरं तर्हि वयम् एवं न अङ्गीकुर्मः यतोहि तेषां स्तरः बुद्धेः स्तरः यथा अस्ति ते तु तथैव कथयिष्यन्ति। यदा पश्यतु वयं चलचित्राणि पश्यामः तर्हि बहु सामान्यं चलचित्रमपि कस्यचित् कृते बहु महत्त्वपूर्णं भवति यतोहि सः न जानाति तत्र उत्कर्षेण अपि वयं प्रदर्शनं कर्तुम् अर्हामः। यथा पश्यतु कालिदासेन यथा दुष्यन्तशकुन्तलयोः कथा वर्णिता तयोः कथाम् अन्यः अपि कश्चन कथयितुम् अर्हति किन्तु तत्र तादृशः चमत्कारः स्यात् वा न स्यात् तर्हि यः सहृदयः अस्ति सः सूचयति अत्र पश्यन्तु एवम् अर्थः भवन्ति। सामान्यजनैः तु तत्र सामान्यजनानां प्रवेशः एव न भवति ते तत्र अवगन्तुमेव न अर्हन्ति अतः सहृदयः श्लाघ्यः इति तत्र सूच्यते। अग्रे इतोपि स्पष्टीकरणं दीयते तत्र वाच्यः प्रसिद्धो यः प्रकारे उपमादिभिः। इदानीम् अग्रे वाच्यार्थस्य वर्णनं न करिष्यन्ति साक्षात् प्रतीयमानार्थविषये एव कथनीयमस्ति अतः एकया पङ्क्त्या अत्र सूच्यते यत् वाच्यविषये प्रागेव बहु वर्णितमस्ति उपमादि तत्र एकम् उपलक्षणत्वेन सूचितं तत्र वाच्यः प्रसिद्धो यः प्रकारैः उपमादिभिः बहुधा व्याकृतः सोऽन्यैः अन्यैः काव्यलक्षणविधायिभिः। ये पूर्वं काव्यलक्षणं कृतवन्तः ते वाच्यार्थविषये बहु उक्तवन्तः अतः वयं तस्मिन् विषये इदानीं न वदामः अग्रे ततो नेह प्रतन्यते अतः तस्मिन् विषये अस्माभिः विस्तारः न क्रियते किमपि विशेषं न कथयति। क्या बोल रहे हैं आनंदवर्धन कि जो वाच्य अर्थ है अभी पहले उन्होंने बता दिया देखो क्रमशः कैसे चल रहा है। सबसे पहले बताया कि ध्वनि नामक तत्व है जो पहले से ही प्रतिष्ठित है किंतु फिर भी कुछ लोगों ने उसका विरोध किया है। वो ये लोग हैं तीन प्रकार के अभाववादी भाक्तवादी और अनिर्वचनीयतावादी। तो इनका ऐसा मत है ठीक है हमने स्वीकार किया इनको पूर्व पक्ष के रूप में हम रखते हैं और अब सहृदयों के हृदय में जिसका चमत्कार पहले से ही ज्ञात है उनको प्रसन्नता मिले अतः हम ध्वनि तत्व का लक्षण कर रहे हैं उसका वर्णन कर रहे हैं है ना। फिर उन्होंने बताया कि जो ये अर्थ होता है जो सहृदय के द्वारा प्रशंसनीय है श्लाघ्य है
वो दो प्रकार का होता है, वाच्यार्थ और प्रतीयमानार्थ। उसमें से जो वाच्यार्थ है, जिसके उपमा आदि प्रकार होते हैं, है ना, जहाँ केवल अलंकारों के द्वारा ही चमत्कार होता है, तो वो शब्द पे आश्रित होगा या अर्थ पे आश्रित होगा, तो वो अभिधा का विषय बनता है या नहीं। तो उस वाच्यार्थ का वर्णन पहले ही जो काव्य लक्षण करने वाले विद्वान हैं उन्होंने कर दिया है, इसीलिए हम उसका विस्तार नहीं कर रहे हैं। इतना पूरा अभी जो हमने पढ़ा उसका सारांश मैंने आपको कह दिया। अब फिर हम आगे चल रहे हैं। अत्र केवलम अर्थालंकार एव एक वाच्यार्थ उत्कर्षं यत्र भवति तेषामेव पठनम् शब्दालंकार प्रायः न एवमपि न वदामः, यतोहि अत्र उपमा उपलक्षणत्वेन वयम् अङ्गीकुर्मः। तत्र सर्वेषाम् अलङ्काराणां सामान्यतया ग्रहणं, तर्हि क्वचित् शब्दालङ्कारैः अपि चारुत्वं भवति, क्वचित् अर्थालङ्कारैः भवति, सर्वेषां ग्रहणं कृतम्। अनन्तरं किमुच्यते, केवलम् अनूद्यते पुनर्यथोपयोगमिति। केवलम् अस्माभिः अनूद्यते, यत्र यत्र अपेक्षा भविष्यति तत्र तत्र वयं तस्मिन् विषये अपि कथयिष्यामः इति कृत्वा अग्रे कथयामः। इदानीं प्रतीयमानार्थः कीदृशः भवति तस्य लक्षणम् अत्र क्रियते। प्रतीयमानं पुनरन्यदेव वस्त्वस्तिवाणीषु महाकविना यत्तत् प्रसिद्धावयवातिरिक्तं भातिलावण्यमिवाङ्गतम्। एतस्मिन् विषये भवद्भिः पठितं स्यात्। सारांशेन वदामि यत् सः प्रतीयमानार्थः अन्यः एव अस्ति, वाच्यार्थः नास्ति। अन्यः इत्युक्तौ प्राक् इदानीं कस्य परामर्शः, वाच्यार्थस्य। सः वाच्यार्थः नास्ति, अन्यः एव अस्ति। क्व वसति, महाकवीनां वाणीषु वसति, सर्वत्र न, सर्वेषां कवीनां वाणीषु अपि नास्ति। अतः महाकवीनां वाणीषु एव तस्य स्थितिः दृश्यते। तत् कीदृशं वर्तते, प्रसिद्ध अवयवाः यथा भवन्ति कस्याचित् अङ्गनायाः, तेभ्यः भिन्नः यः पदार्थः भवति, लावण्यपदार्थः, तत्र तादृशी स्थितिः तस्य, तथैव प्रतीयमानार्थस्यापि स्थितिः काव्ये भवति। लावण्यविषये तस्मिन् दिने चर्चा जाता स्यात्। अत्र अभिधेयार्थः न ग्राह्यः, लवणस्य भावः इति न ग्राह्यः, अपितु अपूर्वसौन्दर्यम् इति अत्र सूच्यते। तर्हि सुन्दर्यः एवं बहव्यः भवन्ति, किन्तु किमपि एकं तत्त्वमस्ति यत् तासु अपि एका अनिन्द्यसुन्दरी वर्तते। यथा शकुन्तलायाः वर्णनं कृतवान् कालिदासः, अथवा पार्वत्याः यथा वर्णनमस्ति, तर्हि तादृशं लावण्यं सर्वत्र तु न दृश्यते। तर्हि यथा अङ्गनासु लावण्यं तथैव काव्ये प्रतीयमानार्थस्य स्थितिः भवति। तत् क्व भवति, केवलं महाकवीनां वाणीषु एव तस्य स्थितिः भवति। प्रतीयमानं पुनरन्यदेव वाच्यात् वस्त्वस्ति वाणीषु महाकवीनां यत्तत् हृदयसु प्रसिद्धं प्रसिद्धेभ्यो अलङ्कृतेभ्यो प्रतीतेभ्यो अवयवेभ्यो व्यतिरिक्तत्वेन प्रकाशते लावण्यमिवाङ्गनासु। यथा हि अङ्गनासु लावण्यं पृथग् निर्वर्ण्यमानं निखिलावयव्यतिरेकि किमपि अन्यदेव सहृदयलोचनामृतं तत्त्वान्तरं तद्वदेव सोऽर्थः। तत् लावण्यं यथा किमपि भिन्नमेव तत्त्वं भवति, तस्य वयं वर्णनमपि सम्यक्तया कर्तुं न शक्नुमः। यथा ये सौन्दर्यं वर्धयन्ति तादृशानि तत्त्वानि प्रायः लोके प्रसिद्धानि भवन्ति। आँखें सुंदर होना, बाल सुंदर होना, नाक, कान इत्यादि सब एक एक अंग का भी, किंतु उनसे अतिरिक्त वो 50 ऐसी सुंदरियां खड़ी हैं, सभी में वो सभी तत्व उसी अनुपात में सुंदर दिखाई दे रहे हैं, तथापि उनमें से एक ऐसी है जिसमें वो कुछ एक विशेष बात, वो विशेषता ही क्या है, वही लावण्य है। उसी तरह से काव्य में प्रतीयमानार्थ की स्थिति भी होती है। किमग्रे उच्यते, जलमस्ति वा? अस्तु। अग्रे कथ्यते सह्यर्थो
तावत् सामर्थ्याक्षिप्तं वस्तुमात्रम् अलङ्कार रसादयश्चेत्यनेक प्रभेद प्रभिन्नो दर्शयिष्यते। सः अर्थः कीदृशः भवति? वाच्य सामर्थ्येन क्षिप्यते सः अर्थः। पुनश्च वस्तुध्वनिः, अलङ्कारध्वनिः, रसध्वनिः एवं प्रभेदैः दर्शयिष्यते इत्युक्तौ तस्य त्रयः भेदाः भवन्ति। तस्य प्रतीयमानार्थस्य त्रयः भेदाः भवन्ति: वस्तुध्वनि, अलङ्कारध्वनिः, रसध्वनिः। सर्वेषु च तेषु प्रकारेषु तस्य वाच्यात् अन्यत्वम्। यदि कोऽपि कथयेत् यत् अस्तु एतत् अत्र त्रयः भेदाः दर्शिताः, तर्हि अग्रे यथा रसध्वनेः एव उत्कर्षं प्रदर्शयिष्यते, तर्हि सः ध्वनिः भिन्नः भवतु, वस्तुध्वनि अलङ्कारध्वनि इति मास्तु, वाच्यार्थे एव तेषां ग्रहणं भवेत्। तर्हि अत्र स्पष्टीक्रियते तेषु प्रकारेषु सर्वेषु वाच्यादन्यत्वम् इत्युक्तौ वस्तुध्वनौ अपि तत्र वाच्यार्थे वस्तुध्वनेः अपि अन्तर्भावः न शक्यते। वाच्यार्थः भिन्नः एव भवति, ध्वनिः अथवा प्रतीयमानार्थः भिन्नः एव भवति। एते त्रयः अर्थाः वाच्यार्थेभ्यः भिन्नाः इति आनन्दवर्धनस्य मतं भवति। तथा हि आद्यस्तावत् प्रभेदो वाच्यात् दूरं विभेदवान् स हि कदाचित् वाच्ये विधिरूपे प्रतिषेधरूपः यथा। इदानीं क्रमेण उदाहरणं दास्यन्ति। प्रथमम् अर्थात् वस्तुध्वनेः पार्थक्यं दर्शयन्ति। कोऽपि पूर्वपक्षी यदि शङ्कां करोति यत् अत्र वस्तुना व्यङ्ग्यः इति यत्र यत्र भवद्भिर्दृश्यते, तर्हि अस्य अन्तर्भावः वाच्यार्थे एव भवतु, तर्हि उक्तं न। एवं वाच्यार्थस्य भिन्ना स्थितिः एव भवति, व्यङ्ग्यार्थस्य भिन्ना एव स्थितिः भवति। तत्र रसध्वनेः विषयः नास्ति चेदपि तत्र वस्तुध्वनेः विषयः भवति। किमर्थम् इति अत्र उदाहरणेन सर्वं दर्शयिष्यते। तर्हि प्रथमं कदाचित् वाच्ये विधिरूपे प्रतिषेधरूपः यथा। क्या बताना चाह रहे हैं? बाकी क्रमशः उदाहरण के द्वारा विषय को पुष्ट करेंगे। कैसे? कोई अगर ये प्रश्न करता है कि वाच्यार्थ और प्रतीयमानार्थ, आपने दो भेद बताए और आगे रसध्वनि का उत्कर्ष प्रतिपादित करने वाले हैं। तो रस तो कहा है कि स्वप्न में भी वाच्य नहीं होता, तो ठीक है, वो ध्वनि का विषय है। किंतु ये वस्तु और अलंकार जो है, इनका तो हम वाच्य में ग्रहण कर सकते हैं। तो उसका खंडन करने के लिए एक एक को क्रमशः बता रहे हैं। तो पहला जो प्रकार है वस्तुध्वनि, वहाँ पे बता रहे हैं कि देखिए, अभी हम आपको स्थिति बताते हैं कि इस काव्य में वाच्यार्थ भिन्न है और प्रतीयमानार्थ भिन्न है। तो उसका पहला उदाहरण, यत्र विधि रूपे कदाचित् वाच्ये विधि रूपे प्रतिषेध रूपः व्यङ्ग्यः। व्यङ्ग्यः अत्र उक्तः नास्ति, तद् भवद्भिः ज्ञातव्यम्। यत्र वाच्यस्तु विधिरूपः दृश्यते, किन्तु व्यङ्ग्यार्थः निषेधरूपं वयं पश्यामः। व्यङ्ग्यार्थं निषेधरूपं पश्यामः। अस्मिन् पद्ये वयं यः एव विचारं कृतवन्तः, तत्र भिन्नदृष्ट्या वयं तत्र अनुमानेन कथं अर्थस्य उपलब्धिः भवेत् इति महिमभट्टः कथयति। तत्र मम्मटेन खण्डनं कृतम्। अत्र तु विधिनिषेधः कथं वाच्यः विधिः, कथं व्यङ्ग्यः निषेधः इति सूच्यते। तर्हि भ्रमधार्मिकविस्रब्धः विश्वस्तः इत्यपि पाठः भवति। भ्रमधार्मिकविस्रब्धः स शुनकोद्यमारितस्तेन गोदावरीनदीकूललतागहनवासिना तृप्तसिंहेन। अस्य अर्थं यः एव ज्ञातवन्तः, अतः अर्थं न वदामि। आनन्दवर्धनेन किमुच्यते अत्र? लोचनकारेण बहु उक्तमस्ति। अग्रे द्वितीयम् उदाहरणमेव दत्तं। तर्हि अत्र वक्तव्यम् एतावदेव अस्ति तेन, यत् अत्र वाच्यार्थे तु एवं ज्ञायते, भ्रमधार्मिक इत्युक्ते विधिरूपः। धार्मिकस्य अत्र भ्रमणं स्यात् इति विधिरूपः वाच्यार्थः। किन्तु वस्तुतः व्यङ्ग्यार्थः कः अस्ति?
मा भ्रम निषेधः। तर्हि व्यङ्ग्यार्थः निषेधरूपः वर्तते। अत्र पश्यन्तु, भवन्तः यदि वदन्ति वाच्यार्थः एव यदि प्रतीयमानार्थः अथवा वाच्यार्थे एव वस्तुध्वनेः अन्तर्भावः, तर्हि कथम् अन्तर्भावः शक्यते? वाच्यार्थस्तु भिन्नः एव, व्यङ्ग्यार्थः भिन्नः एव, अतः द्वयोः समानाधिकरण्यं वक्तुं न शक्यते। द्वितीयम् उदाहरणं यच्छन्ति, क्वचित् वाच्ये प्रतिषेधरूपे विधिरूपो यथा, अर्थात् यत्र वाच्यार्थे निषेधः दृश्यते किन्तु व्यङ्ग्यार्थः तु विधिरूपः अस्ति। उदाहरणं पश्यामः, श्वश्रूरत्र निमज्जति, अत्राहं दिवसकं प्रलोभय, हाँ वदन्तु पद्यं। हम दिवसकं प्रलोकय मा पथिकरात्र्यन्तः शय्यायाम् आवयोः शयिष्ठाः। अत्र द्वितीयः पाठः अपि लभ्यते। तर्हि अस्मिन् विषये भवन्तः पूर्वमपि पठितवन्तः। काचित् नायिका पथिकं कथयन्ती अस्ति यत् अत्र मम श्वश्रूषेते, अत्र अहं शये, भवान् मध्याह्ने एव अत्र दिवसे एव प्रलोकय, नो चेत् किं भवति, भवान् रात्रौ एवं यत्र भवता न गन्तव्यं तत्र भवान् गत्वा न पततु इति सा सूचयन्ती अस्ति। तर्हि अत्र सा किं कुर्वती अस्ति? निषेधं कुर्वती अस्ति। किं? मा निर्मक्षसि, न निर्मक्षसि इति वद, मा पथिकरात्र्यन्धशय्यायाम् आवयोः शयिष्ठाः इति सा निषेधम् अत्र कुर्वती अस्ति, किन्तु वस्तुतः सा किम् अपेक्षते? विधिमेव कथयन्ती अस्ति न, भवान् अवश्यं मम शय्यायां पततु इति सा वक्तुम् इच्छति। तर्हि अत्र वयं कथं स्थितिं पश्यामः? वाच्यव्यङ्ग्ययोः भिन्ना एव स्थितिः वर्तते। वाच्यस्तु दृश्यते निषेधरूपार्थः, किन्तु व्यङ्ग्यः विधिरूपार्थः। वो बोल रही है कि तुम दिन में अच्छे से देख लो, यहाँ मेरी शैया में मत गिर जाना, और वो चाह रही है मेरी शैया में अवश्य गिर जाना। तो यहाँ पे व्यंग्य कैसा है? विधि रूप, और वाच्य कैसा है? निषेध रूप। तर्हि द्वयोः समानाधिकरण्यं तु वयं न पश्यामः। यत्र वाच्यार्थः तत्रैव व्यङ्ग्यार्थस्य अन्तर्भावः कर्तुं न शक्यते इति द्वितीयेन उदाहरणेन अत्र आनन्दवर्धनेन सूच्यते। पुनश्च तृतीयोदाहरणे किमुच्यते? क्वचित् वाच्ये विधिरूपे अनुभयरूपो यथा, व्रज ममैवैकस्यात् भवन्तु निःश्वासरोदितव्यानि, मातवापि तया विना दाक्षिण्यहतस्य जनिषत। सा स्वनायकं प्रति वदति। सः नायकः कीदृशः? सः दक्षिणनायकः वर्तते। दक्षिणनायकः कीदृशः भवति? एतत् लक्षणं तस्य उक्तमस्ति। कुत्र? दशरूपके उक्तमस्ति कदाचित्। अनेकमहिलासु यस्य रागः भवति तादृशः नायकः भवति दक्षिणनायकः। तर्हि सा किं वदति? व्रज, गच्छतु, मम एव एकस्या भवन्तु निःश्वासरोदितव्यानि। मम एव एतत् सर्वं भवतु। किं किम्? अहमेव निःश्वासं दीर्घश्वासं स्वीकरोमि विरहे, अहमेव रोदिमि, ममेव सर्वं दुःखं भवतु इति तस्याः कथनं। भवान् गच्छतु, ममेव एतानि सर्वाणि दुःखानि भवन्तु, अहमेव रोदनमपि करोमि, सर्वम् अहमेव करोमि। किमर्थम् इति चेत् तया विना, यां त्यक्त्वा भवान् इदानीं मम पुरतः अत्र आगतः अस्ति एवं चाटुवचनं किमपि वक्तुं, तर्हि तया विना भवतः अपि एतत् सर्वं मा भवतु। किमर्थं? भवान् दाक्षिण्यमाचरति इत्युक्तौ सा जानाति अयम् अन्यासु महिलासु अपि अनुरक्तः वर्तते। तर्हि किं कथयति? व्रज, गच्छतु, गच्छ, इतः गच्छ। किन्तु वस्तुतः
अत्र व्यङ्ग्यार्थस्य स्थितिः कीदृशी? स किं वक्तुम् इच्छति इत्युक्तौ यः श्रोता अस्ति, यः नायकः, सोऽपि एवं तत्त्वतः ज्ञातुं न अर्हति। यम् इच्छति अहम् अत्र भवामि अथवा यं न इच्छति अहमत्र भवामि इत्युक्तौ इतः अहं गच्छामि, यं किम् इच्छति, कोपे तस्याः कोपवचनम् एतत्। तर्हि अत्र व्यङ्ग्यार्थे वयं द्वयमपि पश्यामः, उभयत्रापि चमत्कारः दृश्यते, सः तत्र तिष्ठेत् अथवा गच्छेत् इति। तर्हि वाच्यार्थे तु विधिरूपः एव, किन्तु व्यङ्ग्यार्थे अनुभयरूपं। विधिः अपि स्पष्टतया न ज्ञायते, निषेधोऽपि स्पष्टतया न ज्ञायते। एवं तृतीयम् उदाहरणं दत्तं। किम् आनन्दवर्धनः प्रदर्शयितुम् इच्छति? यत् वाच्यार्थः भिन्नः भवति, व्यङ्ग्यार्थः भिन्नः भवति। व्यङ्ग्यार्थः अथवा तृतीयमानार्थः, सः प्रतीयमानार्थः इत्येव प्रयोगं करोति प्रायः। चतुर्थम् उदाहरणं पश्यामः। क्वचित् वाच्ये प्रतिषेधरूपे अनुभयरूपो यथा। अत्र प्राकृतभाषया एव उदाहरणानि प्रायः दत्तानि सन्ति। वयं संस्कृतच्छायां पठामः। प्रार्थये तावत् प्रसीद निवर्तस्व मुखशशिज्योत्सना विलुप्तमोनिवहे अभिसारिकाणां विघ्नं करोष्यन्यासामपि हताशे। हताशे एतत् सम्बोधनम्। अस्य पद्यस्य भिन्नभिन्नप्रकारकम् अर्थं कृतवन्तः ये सर्वदयाः सन्ति, ते अत्र भिन्नं भिन्नम् अर्थं पश्यन्ति। तर्हि कश्चन नायकः अस्ति, सः नायिकां किं कथयति? यत् अहं प्रार्थनां करोमि, भवती प्रसन्ना भवतु, निवर्तस्व एवं वदति। अर्थात् लौटो। लौटो इति यदि वयं वदामः, अस्य अर्थद्वयमपि भवति। कथं? हिंदी में भी हम बोलते ना कि अच्छा लौटो, तो किधर लौटो यानी पलट के आओ या वापस जाओ एवं। तर्हि अत्र ज्ञानं न भवति, स किं वक्तुम् इच्छति। तर्हि अत्र लौटो एवं ज्ञायते तस्य गमनाभावः, इत्युक्ते निषेधः दृश्यते। किन्तु यदा व्यङ्ग्यार्थं पश्यामः चेत् सम्पूर्णस्य अर्थमपि जानीमः, व्यङ्ग्यार्थमपि पश्यामश्चेत् तत्र ज्ञानं न भवति, तत्र विधिः अस्ति अथवा निषेधः अस्ति। तर्हि एकवारम् अर्थं सूचयामि। अस्तु, पुनः आगच्छति यत् पश्यामि। तर्हि सः किं प्रार्थनां करोति कि यत् भवती प्रसन्ना भवतु, किमर्थम् अधुना न गच्छतु। भवती गच्छति चेत् भवत्याः मुखे यादृशी कान्तिः वर्तते, ज्योत्स्ना वर्तते, तया कान्त्या तेन प्रकाशेन किं भवति, याः अन्याः अभिसारिकाः गच्छन्त्यः सन्ति तासां कृते अपि तत्र व्यवधानं भविष्यति। इतना उसकी मुख में चमक है कि वो अगर बाहर निकलेगी तो जो अंधकार है मार्ग पर वो प्रकाशित हो जाएगा। उस प्रकाश के कारण क्या होगा, तो दूसरी अभिसारिकाएं छुप छुप के जा रही हैं किसी प्रिय से मिलने के लिए, उनके कार्य में भी बाधा उत्पन्न हो जाएगी। अर्थात उनको भी लोग जान जाएंगे कि ये अभिसार के लिए जा रही है। तो क्या कहा कि तुम जो है खुद की तो हानि कर ही रही हो, लेकिन उन अन्य स्त्रियों के लिए भी तुम क्या कर रही हो, हानि, या उनके कार्य में भी, उनके सुख में भी तुम बाधा का उत्पादन कर रही हो, ऐसा वो उसको कह रहा है। किंतु अत्र एवं सामान्यार्थः नास्ति। किंचित फोन पश्यामि एतत् स्थगयतु।